ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु तत्र अपत्याधिकारप्रकरणस्य उपसंहरणं गतपाठे कृतवन्तः। तत्प्रकरणं समाप्तिं नीतवन्तः, सम्पन्नतां नीतवन्तः। तस्य प्रकरणस्य तत्र 46 पाठः अयम् अन्तिमः पाठः प्रवृत्तः। अस्मिन् पाठे अस्माभिः सर्वादौ तावत् सूत्रं पठितं क्रौड्यादिभ्यश्च इति। नाम क्रौड्यादिगणे पठिताः सन्ति ये शब्दाः तेभ्यः श्यङ् इति प्रत्ययः भवति। तत्र उक्तम् अगुरूपोत्तमार्थः अनणीयन्तार्थः च अयम् आरम्भः भवति। क्रमशः च तत्र अस्माभिः क्रौड्या, व्याड्या, गौकक्ष्या इत्यादीनि उदाहरणानि दृष्टानि। तत्रैव गणसूत्रद्वयं पठितं। प्रथमं गणसूत्रं सूतयुवत्याम् इति, द्वितीयं च भोजक्षत्रिये इति अपि पठितं। क्रमशः तत्र सूत्या, भोज्या इति विशिष्टयोः अर्थयोः रूपे द्वे साधिते। ततः अन्तिमं सूत्रम् अस्य प्रकरणस्य पठितं। तत्र दैवयज्ञी शौचिवृक्षी सात्यमुग्रिकाण्डे विद्यभ्योऽन्यतरस्याम् इति। अत्र पठिताः ये 4 शब्दाः तेभ्यः विकल्पेन श्यङ् भवति इति। अगोत्रार्थेऽपि गोत्रार्थेऽपि इत्यपि सिद्धान्तः अस्माभिः तत्र पठितः। श्यङः अभावपक्षे तु इदो मनुष्यजातेः इत्यनेन ङीष् भवति। अतः दैवयज्ञी इत्यादयः अपि प्रयोगाः पक्षे भवन्ति। अन्यथा दैवयज्ञा, शौचिवृक्ष्या, सात्यमुग्र्या, काण्डे विद्या एतानि रूपाणि तु भवन्त्येव। तत्र काण्डे विद्या इत्यत्र काण्ठे विद्या इत्यपि पाठान्तरं भवति इत्यपि अस्माभिः दृष्टम्। इति एतावान् विषयः अस्माभिः गतपाठे पठितः। अपत्याधिकारप्रकरणं च सम्पन्नतां नीतम्। मित्राणि, इदानीं वयं तद्धितप्रकरणस्य अग्रिमम् अवान्तरप्रकरणम् आरभामहे। अग्रिमं प्रकरणं तत्र यद्भवति तस्य नाम भवति रक्ताद्यर्थकप्रकरणम् इति। यद्यपि तत्र किञ्चित् मया वक्तुम् इष्यते। नाम मम हस्ते यत् प्रकाशनम् अस्ति, मोतिलाल् बनारसीदास्तः यत् प्रकाशितम् अस्ति, तत्र प्रकरणस्य नाम लिखति एषः अथ तद्धितेषु चातुरर्थिकप्रकरणम् इति। वस्तुतः इदं चातुरर्थिकप्रकरणं नास्ति। 4 अर्थाः विशेषेण यस्मिन् प्रकरणे उक्ताः सन्ति तत्प्रकरणं तु अग्रे आरब्धं भवति। तत्र 4 अर्थाः तदस्मिन् अस्ति इति देशे तन्नाम्नि, तेन निर्वृत्तं, तस्य निवासः, अदूरभवश्च, एते 4 अर्थाः पठिष्यन्ते। तेषां न च अत्र अन्तर्भावः। अतः अत्र एवं रीत्या प्रकरणस्य कथनारम्भः न युज्यते। आम्,
चातुरर्थिकप्रकरणम् अपि अस्मिन् एव द्वितीये पादे एव अन्तः भवति, नाम तत्र अग्रे तानि सूत्राणि वर्तन्ते। परन्तु तेषाम् अथवा तस्य प्रकरणस्य अधुना आरम्भः न जातः वर्तते। अतः अधुना ये अर्थाः वर्तन्ते तेषु प्रथमः अर्थः भवति तेन रक्तं रागात् इति, नाम तेन रक्तम् इति अर्थः अस्ति। अपि च एकः एव अर्थः अत्र नास्ति, यतः गतप्रकरणे तु अस्माभिः प्राधान्येन तत्र अपत्यार्थः चर्चितः। प्रकृते एकः एव अर्थः नास्ति, अत्र अन्येपि भिन्नाः अन्येपि अर्थाः वर्तन्ते। यथा नक्षत्रेण युक्तः कालः इति एकः अर्थः अस्ति, दृष्टं साम इति एकः अर्थः अस्ति, परिवृतः रथः इति अपरः अर्थः वर्तते। एतादृशाः संस्कृतं भक्षाः, सास्मिन् पौर्णमासीति, सास्य देवता, एतादृशाः अर्थाः अत्र बहवः वर्तन्ते। नाम कश्चन एक एव अर्थः अस्मिन् प्रकरणे अस्ति इति नास्ति। अत्र प्रथमः अर्थः भवति रक्तार्थः, अर्थात् तेन रक्तम् इति अर्थः प्रथमः भवति इति कृत्वा अस्य प्रकरणस्य विद्वद्भिः नामकरणं कृतं रक्ताद्यर्थकप्रकरणम्। प्रायः भट्टोजिदीक्षितमहोदयेन अपि एवमेव अस्य प्रकरणस्य नामकरणं कृतं स्यात्। परन्तु अत्र तु मम सविधे यत् पुस्तकमस्ति, प्रसिद्धं पुस्तकमिदमपि कदाचित् भवतामपि हस्तेषु स्यात्। तत्र अधुना चातुरर्थिकप्रकरणमिति विलिख्य पुनः अग्रे यदा चातुरर्थिकप्रकरणम् आरब्धं भवति तत्र पुनः लिखितम् अस्ति अथ चातुरर्थिकाः। अतः तन्नेदं युज्यते। अतः वयम् अस्य प्रकरणस्य व्यवहारं रक्ताद्यर्थकप्रकरणत्वेन एव करिष्यामः इति अत्र स्पष्टतायै आदौ मया उक्तम्। अन्यानि यानि कानिचनपि पुस्तकानि दृश्यमानानि सन्ति, सर्वेषु अपि पुस्तकेषु तत्र अस्य प्रकरणस्य नाम रक्ताद्यर्थकप्रकरणम् इत्येव उक्तं वर्तते। स्वयमपि च अयं तान् अर्थान् पठित्वा अन्ते वदन् भविष्यति व्याख्याता इति रक्ताद्यर्थाः एवं रीत्या, अथवा ये अर्थाः अत्र आगच्छन्तः भविष्यन्ति तेषाम् आरम्भे वा परिसमाप्तौ वा किञ्चित् वदिष्यति स्वयमपि व्याख्याता। अतः अयं दोषः वा अथवा परिवर्तनं वा अस्माभिः अवश्यं बुद्धौ स्थापनीयम्। सम्यक्। एवं तर्हि वयम् अस्माकं क्रमे तद्धितेषु तृतीयस्य प्रकरणस्य आरम्भं कुर्मः। सर्वादौ अस्माभिः सर्वसाधारणाः अपत्यादिप्रत्ययाः पठिताः आरम्भे, प्राग्दीव्यतोऽण् दित्यादित्यपत्युत्तरपदान्यः इत्यादीनि सूत्राणि यत्र आसन्। ततः परम् अपत्याधिकारप्रकरणं पठितं। तृतीयम् इदं प्रकरणम् इदानीम् अस्माभिः रक्ताद्यर्थकप्रकरणं पठ्यते। यद्यपि पूर्वं यत् प्रकरणद्वयं पठितं तद् एकेनैव प्रकरणेनापि उच्यते, परन्तु ते प्रत्ययाः, तत्र ये प्रत्ययाः पठिताः नाम प्रथमे प्रकरणे, ते प्रत्ययाः केवलाय अपत्यप्रकरणाय एव न सन्ति, नाम अपत्यार्थे एव न सन्ति, अपत्यार्थात् बहिर्भूतार्थे अपि ते प्रत्ययाः भवन्ति इति कृत्वा आरम्भे एव तत्र प्राग्दीव्यतोण् इति ये अपत्यार्थादपि बहिः विद्यमानेषु अर्थेषु, बहिः नाम अष्टाध्याय्याम् अपत्यार्थाधिकारादपि बहिः ये अन्य अर्थाः उक्ताः सन्ति तेषु अपि अर्थेषु प्राग्दीव्यतोण् इत्येवमादयः प्रत्ययाः ये तत्र प्रथमे प्रकरणे सङ्कलिताः तेषां तत्र पृथक्तया परिगणनं कृतम्। अतः ते अपत्याधिकारे अपि भवन्ति, अपत्याधिकारात् बहिर्भूतेषु अर्थेषु अपि अन्तर्भवन्ति इति कृत्वा
तत्प्रकरणं पृथक्तया पठितं ग्रन्थे अपि अस्माभिरपि पृथक्तया एव तस्य परिगणनं कृतम् एवञ्च तद्धितेषु तृतीयस्य प्रकरणस्य आरम्भः अस्माकं क्रमे भवति। तत्र वयं जानीमः एतावता अष्टाध्याय्याम् अपि चतुर्थाध्यायस्य प्रथमः पादः सम्पन्नतां गतः वर्तते। तत्र आदौ अस्माभिः स्त्रीप्रत्ययप्रकरणे कानिचन सूत्राणि पठितानि, ततः अविशिष्टानि सूत्राणि अत्र अपत्याधिकारप्रकरणे पठितानि वर्तन्ते। प्रायशः अस्माकं चतुर्थाध्यायस्य प्रथमः पादः अस्माभिः पठितः अभूत्। सम्यक्। इदानीं तत्र अग्रिमं सूत्रं पठनीयम् अस्ति। अग्रिमं नाम अग्रिमपादस्य प्रथमं सूत्रम्। अतः द्वितीयः पादः इदानीम् आरम्भः भवति। द्वितीयपादम् आदाय अष्टाध्यायी अपि पुरतः भवतु। कौमुद्यामपि प्रायशः तत्क्रमेण एव सूत्राणि उच्यमानानि सन्ति इति यथा भवद्भिः पूर्वं दृष्टमेव। सूत्रं भवति तेन रक्तं रागात् इति। अस्तु इति कथयति। तत्र सूत्रस्य पदच्छेदं यदि वयं पश्यामः तर्हि सूत्रे प्रथमं पदं भवति तेन, द्वितीयं पदं भवति रक्तं, तृतीयं पदं भवति रागात्। प्रथमं पदं तृतीयाविभक्तेः एकवचने अस्ति, जानीमः। तच्छब्दस्य रक्तम् इति प्रथमान्तं वर्तते, रक्तशब्दस्य नपुंसकलिङ्गे प्रथमाविभक्तेः एकवचने। रागात्, रागात् इति रागशब्दस्य पञ्चमीविभक्तेः एकवचने वर्तते। एतत् सूत्रं प्रति समर्थानां प्रथमाद्वा इति यदस्माभिः पूर्वं पठितं तस्य अत्रापि अधिकारः अस्ति। क्व यावच्च तस्य अधिकारः भवति इत्यपि अस्माभिः पूर्वं समर्थानां प्रथमाद्वा इत्यत्र एव विशेषेण पठितमस्ति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र लभ्यते, अनुवर्तते इत्यर्थः। समीचीनम्। अर्थः कर्तव्यः, तदर्थं व्याख्याता अनुसर्तव्यः। पश्यन्तु, व्याख्याता अत्र अस्मिन् मम पुस्तके अपि किम् उच्यमानमस्ति, अथ तद्धितचातुरर्थिकप्रकरणं निरूप्यते, वस्तुतः न युज्यते। बालमनोरमायामपि अयं पाठः न युज्यते। कुतः इति चेत् बालमनोरमायाः यदि पाठभेदान् पश्यामः तर्हि तत्र दृश्यते कथम्, अथ तद्धितरक्ताद्यर्थकप्रकरणं निरूप्यते इति। अतः अस्य पाठस्य लेखने अस्मिन् पुस्तके मोतिलाल् बनारसिदास् इति इत्यतः प्रकाशिते पुस्तके कश्चन दोषः वा भ्रमः वा सञ्जातः वर्तते इति कृत्वा इदम् अस्माभिः नितान्तं परिष्करणीयम्। पुनः यदा अस्य प्रकरणस्य समाप्तिः भविष्यति, रक्ताद्यर्थकप्रकरणस्य, तर्हि तत्र सर्वान्ते इदमपि न लिखति एषः इति चातुरर्थिकप्रकरणं समाप्तम् इति न लिखति, तत्र किमपि न लिखत्येव। अतः प्रायः टङ्कणगतः प्रमादः अयम् इति भवितुम् अर्हति, अथवा विशिष्टा काचित् अत्र युक्तिः भविष्यति यदि, तर्हि सा अनुपदमेव अग्रे स्पष्टा भविष्यति। समीचीनं भवतु नाम। एवं तर्हि तत्र सूत्रस्य आरम्भः कृतः वर्तते। व्याख्याता कथयति तेन रक्तं रागात्, अग्रे कथयति रज्यते इति मूले। पश्यन्तु किमुक्तं, रज्यते अनेन इति रागः। को नाम रागः? येन रज्यते। रज्यते इत्यस्यापि कः अर्थः? कथयति रज्यते, व्याख्याता स्पष्टीकुर्वन् अस्ति। रज्यते अर्थात्
वर्णान्तरं प्राप्यते। अर्थात् इति शब्दः नास्ति तत्र, तत्तु मया सरलबोधाय मध्ये अन्वयसौकर्याय योज्यमानं पदम् अर्थात् इति। आं, तर्हि किमुच्यते? रज्यते अर्थात् वर्णान्तरं प्राप्यते। वर्णः अत्र कः विवक्षितः इति चेत् ब्राह्मणक्षत्रियवैश्यशूद्रादयः वर्णाः अत्र न विवक्षिताः। अत्र रक्तं, पीतं, लोहितं, हरितम् इति एतादृशाः वर्णाः अत्र विवक्षिताः वर्तन्ते। समीचीनम्। अतः किं कथयति? रज्यते वर्णान्तरं प्राप्यते अनेन इत्यर्थे रञ्जेः करणे घञ्, नाम रागशब्दस्य सिद्धिः उच्यमाना अस्ति। रञ्जेः अर्थात् रञ्जधातुः एकः अस्ति। रञ्ज रागे इत्यस्मिन् अर्थे स च धातुः तत्र भ्वादिगणे अपि पठ्यते, दैवादिगणे अपि पठ्यते। गणद्वये अपि समानः एव अर्थः भवति तत्र, एवं खलु? अतः तत्र रज्यते अनेन इति रागः इति व्युत्पत्तिः कथम् उत्पद्यते इति चेत् तत् व्याख्याता कथयति। रञ्जेः करणे अर्थात् रञ्जधातोः करणे, करणार्थे, करणञ्च किम् इति अस्माभिः कारकप्रकरणे ज्ञातमेव। कथयति? घञ् कृते, नाम घञ् प्रत्ययः अत्र भवति। ततः का स्थितिः जायते? रञ्च् घञ्, घञः किमवशिष्यते? अ। करणे अस्ति, करणे घञः विधानम् अस्माभिः कृदन्तेषु पठिष्यते। ततः एकं वार्तिकम् अस्ति, किं? घञ् च भावकरणयोः इत्यनेन न लोपः भवति। तत्र घञ् च भावकरणयोः इति वार्तिकं वा सूत्रं वा इति सकृत् विचारणीयम्। आं, सूत्रम् अस्ति। षष्ठाध्याये चतुर्थपादे इदं सूत्रं भवति। भावकरणवाचिनि घञ् परतः रञ्चेः उपधायाः नकारस्य लोपः भवति। अस्तु, वार्तिकं नास्ति, सूत्रम् अस्ति। आं, तर्हि अनुनासिकः वर्तते खलु? कः? रञ्ज इत्यत्र श्रूयमाणः ञ इति वर्णः। वस्तुतः सः मूलतः न इति भवति। नकारस्य एव अनुस्वारः, ततः परसवर्णादिकं कृत्वा रञ्ज इति लभ्यते। साक्षात् ञकारः तत्र नास्ति। अतः अनुनासिकः कः वर्तते? नकारः। अतः तस्य एव लोपः क्रियते। पश्यन्तु, घञ् च भावकरणयोः इति न लोपे का स्थितिः जाता? रज् अ। चजोः कुघृण्यतोः इत्यपि सूत्रमेकं पठिष्यते। इति कुत्वे, नाम एतेन कुत्वं क्रियते, नाम तत्र रज् इति लब्धं खलु, तस्य यः जकारः वर्तते, ज वर्णः वर्तते, तस्य ज वर्णस्य स्थाने ग वर्णः कुत्वेन आगच्छति। किं लभ्यते? रग् अ, रग् अ इति लब्धं खलु। ततः कथयति उपधावृद्धौ इति। केन? अत उपधायाः राग् अ मेलनेन रागशब्दः इत्यर्थः। नाम रागशब्दस्य तत्र सिद्धिः कृता, तस्य अर्थः च अस्माभिः ज्ञातः, मूलेपि उक्तमेव अस्ति। रज्यते अनेन इति रागः, नाम येन वर्णान्तरं प्राप्यते इत्युक्तं। पूर्वं तस्य कश्चन वर्णः आसीत्, पुनः तादृशवर्णविशेषः तत्र लेपितः भवति यदि, अथवा लिप्तः भवति यदि, तर्हि तेन तत्र तस्य
नाम प्राप्तिः या वर्तते, भिन्नवर्णप्राप्तिरूपिणी या क्रिया वर्तते, सा च क्रिया येन सम्भवति सः रागः पदार्थः द्रव्यविशेषः वा इति अग्रे कथयति। तथा च रागशब्देन रञ्जनसाधनं द्रव्यम् उक्तं भवति। नाम येन रञ्जनं क्रियते, नाम वर्णान्तरप्राप्तिः येन क्रियते तादृशं रञ्जनं हिन्दीभाषायां कथयन्ति रङ्गना। अतः कथयति तथा च रागशब्देन रञ्जनसाधनं द्रव्यम् उक्तं भवति। नाम येन रञ्जनं क्रियते तादृशं साधनं यद्द्रव्यं भवति तद् रागशब्देन बोध्यं। तेनेति सामान्यनिर्देशः क्व सूत्रे सामान्यतया निर्देशः कृतः वर्तते। तथा च सूत्रस्य अर्थं कथयति। तेन रक्तं वर्णान्तरं प्राप्तं, तेन रक्तम् अर्थात् वर्णान्तरं प्राप्तम् इत्यर्थे रागात् अर्थात् रञ्जनद्रव्यवाचकात् तृतीयान्तात् अण् स्यादित्यर्थः। तृतीयान्तात् कुतः? तेन रक्तं, तेन इति तृतीया श्रूयते खलु। समर्थानां प्रथमाद्वा इत्यनेन प्रथमं पदं यत् सूत्रे वर्तते तेन विग्रहे तन्निर्दिष्टं यद् भवति तस्य प्रकृतेः प्रत्ययः भवति, साक्षात् यथा तस्यापत्यम् इत्यादिषु अस्माभिः पठितम्। अतः तृतीयान्ततया एव विग्रहः भविष्यति। यथा तस्यापत्यम् इत्यत्र प्रथमं पदं तस्य इति षष्ठ्यन्तम्, अतः षष्ठ्यन्तात् तत्र षष्ठ्यन्तात् प्रकृतेः एव तत्र षष्ठ्यन्तात् सुबन्तादेव तत्र अस्माभिः अपत्यार्थः विहितः, एवं खलु। अत एव दक्षस्य अपत्यं दाक्षिः इत्यादिः अस्माभिः साधितम् इत्यादि अस्माभिः साधितं। तद्वद् अत्र इदानीं तेन इति तृतीयान्तं वर्तते। अतः अत्र तृतीयान्तादेव उक्ते अर्थे, नाम रक्तं रागात्, तेन रक्तं रागात् इत्यस्मिन् उक्ते अर्थे प्रत्ययः भविष्यति इत्यर्थः। परन्तु अपत्याधिकारप्रकरणे तु सर्वत्र अस्माभिः तस्य इति स्वीकृत्य षष्ठ्यन्तादेव तत्र प्रत्ययाः कृताः। अत्र तु सर्वस्मिन् प्रकरणे न। कुतः? यतः अत्र अग्रे अग्रे अन्ये अर्थाः वर्तन्ते। सर्वत्र रक्ताद्यर्थकप्रकरणे अस्मिन् एक एव अर्थः अस्ति इति नास्ति। ते अर्थाः च तत्तत्समये भविष्यन्ति स्पष्टाः। समीचीनम्। कथयति प्राग्दीप्यतोण् इत्यधिकारात्। नाम अण् स्यात्। अण् कुतः? अण् कुतः आश्रितः इति यदि कोऽपि कथयति तर्हि तदेव प्राग्दीप्यतोण्। तत्र अपत्यादिविकारान्तार्थसाधारणप्रत्ययः पठितः खलु। तस्य विकारः एतावत् पर्यन्तम् अपत्यार्थादारभ्य तत्र प्राग्दीव्यतोण् इत्यपि, तत्रापि प्राग्दीव्यतोण् इति तु तेन दीव्यति खनति चेति चितम्, अर्थात् चतुर्थाध्यायस्य चतुर्थपादस्य द्वितीयं पादं यावदपि तस्य अणः अधिकारः गमिष्यति। वयं तु तावत् चतुर्थाध्यायस्य द्वितीये एव पादे स्मः। अणः अधिकारस्तु चतुर्थं पादं यावत् अस्ति भवतु नाम। अतः इत्यधिकारात् नाम सः अधिकारः अपि अत्र अस्ति एव। अतः तेन रक्तं रागात् इत्यनेन साक्षात् प्रत्ययः न विहितः। कः प्रत्ययः स्यात् इति जिज्ञासायां पूर्वं पठिताः अधिकाराः नितान्तं स्मर्तव्याः, तेषाम् अत्र अनुवर्तनं द्रष्टव्यम्। अतः अत्र अण् एव भवति इत्यर्थः। सम्यक्। एतावदुक्त्वा उदाहरणे प्रविशति। कषायेणेति मूले उक्तं खलु, कषायेण रक्तं वस्त्रं काषायम् इति।
कथयति। कषायो धातुविशेषः रञ्जनद्रव्यं। कश्चन धातुविशेषः नाम रञ्जनाय यद्द्रव्यं भवति तादृशं रञ्जनद्रव्यं, येन रञ्जनं क्रियते, नाम वर्णान्तरप्राप्तिः येन सम्भवति तादृशः पदार्थः अथवा तादृशः धातुविशेषः। तेन रक्तं वर्णान्तरं प्राप्तं, तेन रक्तम् अर्थात् वर्णान्तरं प्राप्तं किं भवति? काषायम् इति भवति। अस्माकं भारतदेशे तत्र अतीव सम्मान्या पूज्या च काचित् परम्परा भवति, सन्न्यासपरम्परा। सन्न्यासिनः महातपस्विनः, अतः वैदिकसंस्कृतौ तावत् तत्र सन्न्यासिनः सन्न्यस्ताः सन्तः अथवा सन्न्यासग्रहणानन्तरं सर्वदापि जीवने यद्वर्णं युक्तानि वासांसि धरन्ति सः वर्णः काषायवर्णः भवति। अतः वर्णपरिचयः अपि अस्माकं यदि अस्ति तर्हि अत्र इतोपि प्रयोगादिषु अस्माभिः विचिन्त्य प्रयोगाः कर्तुं शक्यन्ते। अतः प्रकृते काषायं वस्त्रम् इति सिद्धं भवति। कषायशब्दः भवति, कषायेण रक्तमिति विग्रहः भवति, कषायटा इति तृतीयान्तात् सुबन्तात् अणप्रत्ययः, प्रातिपदिकसंज्ञा सुबुलुक् कषाय अण आदिवृद्धिः, काषाय अ, यकारोत्तरवर्तिनः अकारस्य लोपः, काषाय अ, काषाय सुप्रत्ययः सस्यऋत्विसर्गे सति काषायः इति रूपं सिद्धं भवति। एवम् इति एकं रूपं साधितम्। अग्रे किं कथयति व्याख्याता? माञ्जिष्ठम्, अन्यदपि उदाहरणं दत्तं। तत्र कथयति, मञ्जिष्ठा नाम रत्नद्रव्यविशेषः। यथा कषायमिति धातुद्रव्यविशेषः भवति, तद्वत् मञ्जिष्ठा इति रत्नद्रव्यविशेषः भवति। नाम कश्चन रत्नविशेषः वर्तते, तस्य रत्नविशेषस्य नैव क्षन्तव्यः, रत्नविशेषः इति नास्ति, मया एव पठने प्रमादः क्रियमाणः अस्ति। रञ्जनद्रव्यविशेषः नाम कश्चन द्रव्यविशेषः वर्तते, तेन रज्यते। तद् हिन्दीभाषायां मञ्जीठ इत्यपि कथयन्ति, तत्तद्भाषायां नामान्तरमपि स्यात्। अतः तेन रक्तं माञ्जिष्ठं भवति। यस्य रञ्जनं क्रियते सः तद् वस्त्रमेव भवतु इति नास्ति, तद् गृहमपि भवितुमर्हति, पात्रमपि भवितुमर्हति, घटः अपि भवितुमर्हति, भित्तिः, प्रकोष्ठस्य भित्तिः अपि भवितुमर्हति, यानं विमानं यत्किमपि भवितुम् अर्हति। सम्यक्। अतः तत्र मञ्जिष्ठा नाम रत्नद्रव्यविशेषः इत्युक्तं खलु। तर्हि तत्र स्त्रीलिङ्गे चेत् तर्हि मञ्जिष्ठया रक्तं वस्त्रम् इति वक्तव्यम्। पुंलिङ्गे यदि अस्य शब्दस्य प्रयोगः अस्ति तर्हि मञ्जिष्ठेन रक्तं वस्त्रं, परन्तु व्याख्यातुः अनुसारं तु मञ्जिष्ठा इति स्त्रीलिङ्गे दृश्यमानः अस्ति शब्दः। लिङ्गान्तरे अपि अस्ति एतदर्थं कोशः द्रष्टव्यः। अतः मञ्जिष्ठया रक्तम् अथवा मञ्जिष्ठेन रक्तं वस्त्रम् एव न अन्यत् यत्किमपि तद् माञ्जिष्ठं भवति। अतः तत्र मञ्जिष्ठा इत्यस्मात् शब्दात् अण् ततश्च आदिवृद्धिः आलोपः माञ्जिष्ठ माञ्जिष्ठ वस्त्रं यदि स्वीकृतं विशेष्यपदं तर्हि अत्रापि नपुंसकलिङ्गं भवति माञ्जिष्ठम् इति।
अतः अयं कश्चन प्रयोगः विशिष्टः अत्र प्रदत्तः। तत्र वृत्तिकारेण उदाहरणानि इत्थं दीयन्ते। लाक्षया रक्तं वस्त्रं लाक्षिकं रोचनया नैव तत्तु अग्रिमे उदाहरणे। तेन रक्तम् इत्यस्य उदाहरणानि यच्छन् अस्ति सः। कुसुम्भेन रक्तं वस्त्रं कौसुम्भं, कषायेण रक्तं वस्त्रं काषायम् इति तु दत्तमेव। पुनः माञ्जिष्ठेन रक्तं वस्त्रं माञ्जिष्ठम् इति इमानि अपि। तत्र अतिरिक्तम् एकम् उदाहरणं दृश्यते। कुसुम्भेन रक्तं वस्त्रं कौसुम्भम् इति भवतु नाम। कुसुम्भम् अपि तत्र रञ्जनद्रव्यविशेषः कश्चन स्यात्, द्रष्टव्यं, कोशाः द्रष्टव्याः इति एतत् सूत्रगतः विशेषः भवति। तेन रक्तं रागात् इति। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठिष्यामः। अग्रिमं सूत्रमत्र भवति लाक्षारोचना ठक् इति। तत्र पदपरिचयं प्राप्नुमः। लाक्षारोचनात् इति पञ्चमी विभक्तेः एकवचनं भवति। ठक् इति प्रथमा विभक्तेः एकवचनं भवति। कथं विग्रहः कर्तव्यः? लाक्षा च रोचना च लाक्षारोचनं समाहारद्वन्द्वः अत्र मन्तव्यः। तस्मात् लाक्षारोचनात् ठक् ठक् इति प्रथमान्तं पदं भवति। समीचीनम्। प्रकृतसूत्रं प्रति तेन रक्तं रागात् इति गतसूत्रं समग्रमागच्छति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतत् सर्वमपि लभ्यते। समीचीनम्। तत्र व्याख्याता कथयति अणोपवादः इति। सूत्रार्थः स्पष्टः एव इति कृत्वा न च मूले उक्तः न च व्याख्यात्रा उक्तः। तत्र नाम तृतीयासमर्थाभ्यां लाक्षारोचनाभ्यां, नाम लाक्षा इति शब्दात् आकारान्तः, रोचना इति च यः शब्दः आकारान्तः, ताभ्यां शब्दाभ्यां रागविशेषाभ्यां, नाम रञ्जनद्रव्यविशेषौ एतौ भवतः। अतः आभ्यां प्रातिपदिकाभ्यां तेन रक्तम् इत्यस्मिन् अर्थे ठक् इति प्रत्ययः भवति। प्राग्दीव्यतोण् इति अधिकारवशात् अणप्रत्ययः प्राप्यमाणः आसीत् आभ्यां शब्दाभ्यां, परन्तु अणनेष्टः नेष्टः इति कृत्वा एव ठकः आरम्भः अत्र कृतः। समीचीनम्। उदाहरणानि दत्तानि। लाक्षिकः रौचनिकः इति। सम्यक्। तर्हि कथं विग्रहः? लाक्षिकः इत्यस्य कथं विग्रहः कर्तव्यः इति चेत् लाक्षया रक्तः लाक्षिकः, तर्हि लाक्षा ठक् पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः, अर्थात् पूर्वमेव आ अस्ति, तस्य आ इत्यस्य एव आ इति। एवं खलु? लाक्षा ठ ठ इत्यस्य स्थाने सूत्रमस्माभिः पद्याधिकारप्रकरणे पठितमासीत्। ठस्येकः इत्यनेन सूत्रेण इकादेशः। अतः लाक्षा इका भत्वात् आलोपः लाक्ष इक लाक्षिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति लाक्षिकः इति प्रयोगः सिद्ध्यति। समीचीनम्। एवमेव रञ्जनद्रव्यविशेषः अन्यः एकः भवति रोचना। रोचनया रक्तः रौचनिकः। तत्र रोचना इति शब्दात् ठक् प्रत्ययः एतेन आदिवृद्धिः ओ स्थाने औ भवति। केन? किति च इत्यनेन, यतः ठक् कित् वर्तते।
अत्र तद्धितेषु चामादेः इत्यस्य प्रवृत्तिः नार्हति भवितुम् इत्यतः। अतः अत्र आदिवृद्धौ रौचना आलोपे सति इकादेशे आलोपे च सति रौचनिक इति रूपं सिद्ध्यति। रौचनिकः इति लभ्यते। समीचीनम्। एवं तर्हि कः रौचनिकः व्याख्याता कथयति। पट इति शेषः न आदौ लाक्षिकः इत्यत्र कथयति। पट इति शेषः नाम विशेषणपदानि इमानि भवन्ति। कदाचित् पूर्वं काषायेण रक्तं वस्त्रं काषायं तत्र तु नपुंसकलिङ्गे पठितं, तर्हि अत्र पुल्लिङ्गे कथम् उदाहरणम् इति चेत् तत्र यथा विशेष्यपदं तद्वत् तद्धितान्तानामपि पदं भवति इति वयं जानीमः। तद्धितान्तानामपि लिङ्गं भवति इति वयं जानीमः। अतः वस्त्रं चेत् लाक्षिकं रौचनिकं काषायं, पटः चेत् काषायः रौचनिकः, माञ्जिष्ठः लाक्षिकः वा एवं रीत्या ज्ञातव्यं। लाक्षया रक्तः इति विग्रहः कृतम्, अर्थात् अस्माभिः पठितम् अग्रे। रौचनिकः इति रोचनया रक्तः इति विग्रहः इति। लाक्षारोचना च तत्र नाम रञ्जनद्रव्यविशेषः भवति इति पठितमेव अस्माभिः। अस्तु, सूत्रगतः विशेषः समाप्तः, परन्तु सूत्रसम्बद्धः विषयः इतोपि अवशिष्यते। स च विषयः वर्तते शकलकर्दमाभ्यामुपसङ्ख्यानम् इति वार्तिकम्। तत्र वार्तिके द्वे पदे, शकलकर्दमाभ्याम् इति एकं पदम्, उपसङ्ख्यानम् इति अपरं पदं। तत्र शकलञ्च कर्दमञ्च, शकलकर्दमे यदि पुल्लिङ्गे तर्हि शकलश्च कर्दमश्च, शकलकर्दमौ ताभ्यां शकलकर्दमाभ्याम्, एवं खलु। तत्र व्याख्याता तु नपुंसकलिङ्गे एव कथयन्नस्ति शकलम् इति। शाकलिक इति शकलं रागद्रव्यविशेषः इति। तर्हि कर्दममपि कदाचित् नपुंसकलिङ्गे स्यात्, विशेषाय तु कोशः द्रष्टव्यः भवतु। एवं तर्हि तत्र उच्यते, नाम सूत्रे तत्र शकलशब्दस्य कर्दमशब्दस्यापि ठग्विध्यर्थं तत्र उपसङ्ख्यानं कर्तव्यं। नाम सूत्रं वर्तते कियत् लाक्षारोचना ठक्, परन्तु सूत्रं कर्तव्यं कियत् लाक्षारोचना शकलकर्दमात्। वार्तिककारः सूत्रकारं वदति, नाम लाक्षारोचना शकलकर्दमाठक् एवं रीत्या सूत्रं पठति चेत् तर्हि शाकलिकः कार्दमिकः इत्यादीनि अपि उदाहरणानि सेत्स्यन्ति। अतः शाकलिकः कार्दमिकः इत्येतेपि प्रयोगाः अपेक्षिताः, अत्रापि ठग्विधिः अपेक्षितः इति कृत्वा तत्र व्याख्याता वार्तिककारः अस्माकं कृते तत्र वार्तिकेन सूत्रगतां न्यूनतां प्रपूर्य अस्माकं पुरतः यच्छन्नस्ति। यद्यपि एषा न्यूनता न भवति, यतः सूत्रकारेण तु तत्र एकम् इङ्गितं कृतं, ततः अग्रे अनुसन्धानम् अस्माभिः कर्तव्यं, तच्च अनुसन्धानं वार्तिककारेण कृतम् इत्यर्थः। समीचीनम्। कथयति, तर्हि वार्तिकस्य अर्थः ज्ञातः खलु। नाम शकलशब्दात् कर्दमशब्दादपि तत्र ठग् वक्तव्यः इत्यर्थः। तर्हि शाकलिकः कथयति व्याख्याता, शकलं रागद्रव्यविशेषः इति। तर्हि शकलेन रक्तं वस्त्रं
शाकलिकम् इति। एवमेव कर्दमेन रक्तं वस्त्रं कार्दमिकः इति उदाहरणं भवति। कर्दमं पङ्कस्यापि नामान्तरं भवति। अन्येपि अर्थाः भवितुम् अर्हन्ति। कोशः द्रष्टव्यः अस्तु। अग्रे कथ्यते वृत्तिरिति मूले उक्तम् आभ्यामणपीति वृत्तिः। मूले उक्तं खलु, नाम आभ्यां काभ्यां शकलशब्दात् कर्दमशब्दात् इति शब्दद्वयात् अण अपि भवति। वृत्तिः नाम काशिकाग्रन्थः। अतः तत्र अण यदि भवति तर्हि शकलेन रक्तं वस्त्रं शाकलः अथवा पटः शाकलः, कर्दमेन रक्तः पटः कार्दमः इति अणि सति सिद्धं रूपद्वयं भवति। व्याख्याता कथयति भाष्ये तु नैतदृश्यते, नाम महाभाष्यग्रन्थे इदं नास्ति भोः। इदं वृत्तिकारस्य एव वचनम् अथवा वृत्तिकारस्य एव एषा कल्पना। परन्तु क्वचित् वृत्तिकारः दृष्टवान् स्यात् प्रयोगान्, शिष्टानां प्रयोगान् दृष्टवान्, अतः तान् प्रयोगान् दृष्ट्वा अत्र इत्थं वचनं कृतवान् सः इति ऊह्यते। प्रयोगस्थलं तु द्रष्टव्यं भवतु नाम। तत्र इतोपि कानिचन अग्रे वार्तिकानि सन्ति। अग्रिमं वार्तिकं भवति नील्या नील्याः पञ्चमी विभक्तेः एकवचनं भवति। नीली इति ईकारान्तस्य शब्दस्य अन् इति प्रथमान्तं वर्तते विधीयमानम्। व्याख्याता कथयति वक्तव्यः इति शेषः, नाम नीली इत्यस्मात् शब्दात् अन् इति प्रत्ययः वक्तव्यः इति तत्र उच्यते। सम्यक् कथयति अग्रे नीली औषधिविशेषः, नाम औषधिः वर्तते, मेडिसिन् इति वदन्ति खलु आङ्ग्लभाषायाम्। अतः नीलीशब्दात् नील्या रक्तं वस्त्रं नीलं भवति, एवं खलु, नैलं न भवति। अयम् अणः अपवादः अस्ति। यदि नीलीशब्दादपि अण सञ्जातः तेन रक्तं रागात् इत्यनेन तर्हि तु नैलम् इति स्यात्, तद् अनिष्टं। प्रयोगस्तु कः अपेक्षितः? नीलम् इति। अतः तत्र नीलशब्दात् नीली शब्दात् अन् इति प्रत्ययः वक्तव्यः। नीली भत्वात् नीली इत्यत्र लकारोत्तरवर्तीयः ईकारः तस्य लोपः नील नील सु अं नीलम् इति सिद्ध्यति, एवं खलु। एकः स्वतन्त्रः शब्दः नीलशब्दः औषधिवाचकः यः न स्यात्, तस्मात् तु नैलम् इति स्यात् इति भाति। सः शब्दः कोशे द्रष्टव्यः अथवा मूलतः एव नीलशब्दः नास्ति वा इति द्रष्टव्यं। यदि मूलतः नीलशब्दः नास्ति तर्हि तु तादृशी कल्पना न कर्तव्या। यदि नीलशब्दः नीली इति शब्दादेव लब्धः तर्हि तु नीलम् इत्येव रूपं। परन्तु मन्ये मम कल्पना असङ्गता स्यात्, यतोहि यदि तथा अभविष्यत् तर्हि अवश्यं शास्त्रकाराः लिखन्ति स्म। अतः नीलशब्दः यः श्रूयमाणः वर्तते सः शब्दः नीलीशब्दात् अन् प्रत्यये सत्येव लभ्यते इति अस्माभिः तत्र बुद्धौ स्थापनीयम्। सम्यक् इति विशेषः कश्चन एषोऽपि पठितः। अग्रे पुनः वार्तिकम् अस्ति पीतात् कन्, अत्रापि वक्तव्यः इति शेषः इति वक्तव्यं। नाम पीतशब्दात् तेन रक्तं रागात् इत्यस्मिन् अर्थे अणन अपि तु कन् इति प्रत्ययो भवति इत्यर्थः।
सः नित्, यथा अन्नित् तद्वत् अयमपि नित्। ककारस्य तु इतसंज्ञा न भवति, सः श्रूयते उच्चारणसामर्थ्यात्। अस्तु, तर्हि उच्यते पीतात् कन्, अग्रे किं कथयति, अणोपवादः व्याख्याता कथयति पीतं हरितालकादिद्रव्यम् इत्युच्यते। हरितालकादयः, हरितालकादीनि द्रव्याणि प्रसिद्धानि वर्तन्ते, तानि पीतवर्णानि भवन्ति। तस्य द्रव्यम् अथवा द्रवभागः यः वर्तते तत् पीतम् इत्युच्यते, नाम वर्णविशेषः इत्यर्थः। हरितालकशब्दस्य परिज्ञानाय कोशः शक्यते द्रष्टुं। तत्र शब्दकल्पद्रुमकारं यदि पश्यामः तर्हि हरितालः इत्यत्र किं कथयति, पीतवर्णपक्षिविशेषः। ओहो, तथा वा। हरियाल् इति भाषायां, तर्हि हरितालक इति शब्दः अपि दत्तः अस्ति, परन्तु हरितालक इत्यस्मिन् शब्दे तु हरिताल एव हरितालकः इति, अथवा तादृशवर्णेन रक्तम् इति वा वक्तव्यं। सम्यक्। आम्, तर्हि तत्र उच्यते पीत इत्यस्मात् शब्दात् कन् इति प्रत्ययः वक्तव्यः। अतः पीतकन्, कनः क अवशिष्यते, पीतक, अतः पीतेन रक्तं वस्त्रं किं भवति, पीतकम् इत्येव। अणिसति तु आदिवृद्धिः भवति स्म, पैतकम् इति अनिष्टः प्रयोगः लभ्यते स्म। तन्मा भूत् एतदर्थं वार्तिककारेण तत्र रक्षणं कृतं। सम्यक्। एतावानेव विशेषः अस्मिन् वार्तिके वर्तते। ततः अग्रे कथयति हरिद्रा, नाम वार्तिकान्तरम् अस्ति, हरिद्रा महारजनाभ्यामैं इति। नाम हरिद्रा महारजनाभ्याम् इति एकं पदं वर्तते, पञ्चमीविभक्तेः द्विवचनान्तम्। ऐ इति प्रथमान्तं वर्तते। तत्र हरिद्रा च महारजनं च, हरिद्रा महारजने, ताभ्यां हरिद्रा महारजनाभ्यां, नाम हरिद्रा इत्यस्मात् शब्दात् तेन रक्तं रागात् इत्यस्मिन् अर्थे, महारजन इति अकारान्तात् शब्दात् च तेन रक्तं रागात् इत्यस्मिन् अर्थे ऐ इति प्रत्ययः भवति। एवं खलु। अतः तत्र उदाहरणद्वयं साधनीयं, हारिद्रं माहारजनम् इति च। अतः तत्र उच्यते हरिद्रया रक्तं, ऐ प्रत्ययः कृतः केन, प्रकृतवार्तिकेन, हरिद्रा आदिवृद्धिः, हारिद्रा आलोपः, हारिदृ हारिद्रा। सम्यक्। सु पुरुरूपादिकं कृत्वा हारिद्रम् इति सिद्ध्यति, किं, वस्त्रं। पटश्चेत् हारिद्रः। ततः महारजनेन रक्तं वस्त्रं, तत्र भाषायाम् उच्यते केसर इति शब्दः। प्रायः संस्कृते अपि केसरशब्दः स्यादेव, सत्यम् अस्ति। नागकेशरवृक्षः अतीव सुगन्धितः पदार्थः कश्चन भवति। प्रसिद्ध्या मूलतः काश्मीरप्रान्ते तस्य उत्पादनम् अथवा उत्पत्तिः प्राचुर्येण भवति। अतः तत्र महारजनशब्देन सोऽपि व्यवह्रियते इति। तस्य चूर्णम् अथवा तस्य द्रव्यविशेषः तेन रक्तं वस्त्रं, महारजनेन रक्तं वस्त्रं माहारजनम् इति अस्माभिः तत्र साधनीयं। महारजन ऐ, आदिवृद्धिः माहारजन अलोपः भसौन्यत्वात्, अर्थात् नकारोत्तरवर्तीयः अकारः तस्य लोपः, माहारजन सु माहारजनम् इति रूपं सिद्ध्यति इत्यर्थः। सम्यक्।
तत्र उच्यते व्याख्याता किं कथयति अणोपवादः नाम अणं प्रबाद्य अञ् अत्र यः साधितः यः उक्तः सः तस्य अपवादः। तर्हि कुतः अणापि एतद्रूपद्वयं लभ्यते एव खलु हारिद्रं माहारजनं। तर्हि ऐं कुतः तत् कथयति अग्रे स्वरे विशेषः नाम ञित्स्वरः अत्र अपेक्षितः। ञित्यादिर्नित्यम् इत्यादि व्यवस्था अग्रे पठिष्यते अस्माभिः ञितां स्वरविषये। सा ञित्स्वर एव अपेक्षितः। णिति सति तु अपेक्षितः स्वरः न स्यात्, अतः अयः विधानं। सम्यक् कथयति पश्यन्तु व्याख्याता किं कथयति इति रक्ताधिकारः। अतः निश्चयेन आरम्भे लेखने दोषः जातः अस्ति। नाम तत्र चातुरर्थिकप्रकरणम् इदं अस्मिन् पाठे मम सविधे यः पाठः तत्र अथ चातुरर्थिकाः आरभ्यन्ते इति दोषाय इति वक्तव्यम्। अतः एव तत्र अन्ये टीकाजनाः तत्र रक्ताद्यर्थकप्रकरणमिदम् इत्येव वदन्ति। बालमनोरमायामपि पाठभेदः वर्तते, रक्ताद्यर्थकप्रकरणम् इत्येव कथयन्ति। अतः दोषेण इदं सम्पन्नं भवतु नाम। तर्हि तेन रक्तं रागात् इत्यस्मिन् विषये यावान् विचारः कर्तव्यः आसीत् सः समग्रोऽपि विचारः प्रकृते प्रथमसूत्रद्वयेन अपि च वार्तिकैः एतैः सम्पन्नः भवति। अत्रैव सर्वोऽपि विचारः वर्तते। इतः बहिः यः विचारः, इतः बहिः ये शब्दाः नाम ये शब्दाः साक्षात् अत्र न दृश्यन्ते, रञ्जनद्रव्यविशेषवाचकाः, तेभ्यः अण एव कर्तव्यः। अन्यथा ठक् ऐ इत्यादयस्तु अत्र विशेषं दृष्ट्वा अस्माभिः निर्णेतव्याः। सम्यक् भवतु। इदानीं वयं रक्ताद्यर्थकप्रकरणे अग्रिमम् अर्थं पश्यामः। रक्तादि, तत्र आदि इति शब्दः कृतः खलु नामदानसमये। तर्हि आदिशब्देन तत्र रक्तार्थः आदौ अस्ति येषाम् अथवा यस्य प्रकरणस्य तत् प्रकरणं रक्ताद्यर्थकप्रकरणं भवति। तत्र आदिशब्देन अन्येपि अर्थाः वर्तन्ते, अतः बहवः अर्थाः अत्र अग्रे अस्माभिः पठिष्यन्ते। इदानीम् अग्रिमः अर्थः नक्षत्रेण युक्तः कालः इति पठिष्यते। तत्र सूत्रं नक्षत्रेण युक्तः कालः इत्येव सूत्रम्। सूत्रस्य पदपरिचयं प्राप्नुमः। नक्षत्रेण, नक्षत्रम् इत्यत्र मूलशब्दः नक्षत्र इति भवति। तस्य तृतीया विभक्तेः एकवचने नक्षत्रेण इति भवति। सम्यक्। युक्तः इति प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। कालः इत्यपि प्रथमाविभक्तेः एकवचनान्तमेव भवति। तेन रक्तं रागात् इत्यस्मात् तेन तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति च सर्वम् अत्र लभ्यते। कथयति व्याख्याता अस्मिन्नर्थे, नाम कस्मिन् अर्थे? नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे। प्रथमोच्चारितात्, कुतः अयमर्थः लभ्यते? समर्थानां प्रथमाद्वा इत्यस्य इति व्यवस्था अपि अत्र अनुवर्तते इत्यर्थः। प्रथमोच्चारितं सूत्रे किं वर्तते? नक्षत्रेण इति। अतः नक्षत्रवाचकात् शब्दादेव कस्माच्चित् तृतीयान्तात् अत्र प्रत्ययः भविष्यति इति तु स्पष्टता जायते। सम्यक्। अस्मिन् अर्थे प्रथमोच्चारितात् नक्षत्रवाचकात् शब्दात् प्राग्दिव्यधीयाः प्रत्ययाः यथा यथन् स्युः। एवं खलु? प्राग्दिव्यतीयेषु अर्थेषु ये प्रत्ययाः विहिताः वर्तन्ते, सामान्येन विशेषाः वा। सामान्येन अणादयः सन्ति, विशेषाः केचन स्युः यदि ते वक्ष्यन्ते एव इति अर्थः नक्षत्रेण युक्तः कालः इत्यस्य। सम्यक्।
तत्रोच्यते व्याख्यात्र अग्रे नक्षत्रयुक्तश्चन्द्रमाः नक्षत्रशब्देन विवक्षितः इति। एवं खलु नाम प्रकृते नक्षत्रशब्देन नक्षत्रेण इति यत् सूत्रे पठितं तेन नक्षत्रयुक्तः चन्द्रमाः नाम वदन्ति खलु दैवज्ञाः अथवा गणितज्ञाः चन्द्रमा अधुना अस्मिन् नक्षत्रे वर्तते इत्यादि इत्यादि। तद्वत् नक्षत्रयुक्तश्चन्द्रमाः यः वर्तते सः चन्द्रमाः चन्द्रमसौ चन्द्रमसः चन्द्रः चन्द्रौ चन्द्राः इत्यपि भवति। अतः नक्षत्रयुक्तश्चन्द्रमाः नक्षत्रशब्देन अत्र विवक्षितः वर्तते। क्व नक्षत्रेण इति सूत्रे विद्यमानेन नक्षत्रशब्देन। सम्यक् उदाह्रियते किं तत्र उदाहरणं पश्यन्ति चेत् ज्ञायते। किमुदाह्रियते तत् पश्यन्तु। पुष्येण युक्तमिति मूले पश्यन्तु। पुष्येण युक्तं पौषम् अहः इति। तत्र अश्विनी भरणी कृतिका रोहिणी मृगशिरा आर्द्रा पुनर्वसु इत्यादीनि नक्षत्राणि प्रसिद्धानि। तत्र 27 वा 28 वा अभिजितनक्षत्रमपि मेलयित्वा नक्षत्राणां परिगणनं क्रियते ज्योतिर्विज्ञाने अर्थात् ज्योतिषशास्त्रे। तत्र पुष्यम् इत्याख्यमपि एकं नक्षत्रं। समीचीनं। तर्हि तेन युक्तम् अहः पौषम् अहः इति। पौषमिति उदाहरणं साधनीयं वर्तते। कथयति व्याख्या कथयति पुष्ययुक्तचन्द्रमसा युक्तम् इत्यर्थः। अत्र चन्द्रमाः अपि गृह्यमाणः वर्तते व्याख्याता। तद्यद्यपि सूत्रे नास्ति न च तत्र उदाहरणदानसमये अपि तथा तादृशः विग्रहः मूलकारेण कृतः वर्तते। परन्तु तत्र ज्योतिषशास्त्रीयः व्यवहारः अत्र प्रमाणं भवति। एवं खलु। अपि च भाष्ये अपि एकवारं द्रष्टव्यम् अत्र। यद्यपि तत्त्वबोधिनीकारः कथयति किं पुष्येणेति इत्यत्र कथयति न, ततः पूर्वमपि कथयति नक्षत्रवाचकाः शब्दाः वृत्तिविषये तद्युक्तं चन्द्रमसम् अभिधानाः प्रत्ययं लभन्ते। नाम चन्द्रमसस्य अभिधानं चन्द्रमसः अभिधानं कुर्वन्तः एते नक्षत्रवाचकाः शब्दाः प्रत्ययं लभन्ते इति ज्योतिषशास्त्रव्यवस्थापूर्वकम् एतादृशः अर्थः अत्र कर्तव्यः। अतः एव अग्रे कथयति पुष्येण इति अर्थात् पुष्यसमीपस्थेन चन्द्रमसा इत्यर्थः। नाम अतएव तद् ज्योतिषशास्त्रीयां व्यवस्थाम् आदाय एव प्रकृते तादृशः अर्थः क्रियते। किं पुष्येण युक्तं किमुक्तं पुष्ययुक्तश्चन्द्रमसा युक्तं यत् अहः वर्तते अर्थात् यत् दिनं वर्तते। अहः नाम कालवाचकः एव खलु शब्दः। अतः नक्षत्रेण युक्तः कालः नाम तत्र कालशब्दः एव न गृह्यते, कालवाचकाः शब्दाः गृह्यन्ते। यथा अहः रात्रिः वर्षं दिनं यत्किमपि। सम्यक्। तर्हि तत्र पौषम् अहः इति रूपं साध्यते। तच्च रूपम् अस्माभिः अग्रिमे उदाहरणे अग्रिमे पाठे साधयिष्यते। अत्र अतीव विशिष्टाः विचाराः अग्रे अस्माभिः कर्तव्याः वर्तन्ते। अतः अद्यतनपाठे तावत् एतावन्तमेव विषयं वयं पठित्वा अत्रैव पाठस्यास्य उपसंहरणं करिष्यामः। अत्रैव मङ्गलं करिष्यामः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च रक्ताद्यर्थकप्रकरणस्य
प्रथमः एषः पाठः सम्पन्नतां गतः। अग्रिमे पाठे पुनः अग्रे पठिष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः।